ओम अथः सप्तमोऽध्यायः तृतीयः पादः देविका शिंसपादित्यवाडदीर्घसत्र श्रेयसामाथ कैकयमित्रयुप्रलयानां यादेर्यः न यवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामयि च द्वाराधीनां च न्यग्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च स्वादेरी पदान्तस्यान्यतरस्याम् उत्तरपदस्य अव्यवादृतौ सुसर्वार्धाजनपदस्य दिशो अमदराणं प्राचां ग्रामनगराणां संख्याया संवत्सरसंख्यस्य च वर्षस्य भविष्यति परिमाणन्तस्य असंज्ञासाणयो जे पृष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुसतीकादीनां च देवताद्वन्द्वे च निन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलधेनुवलजान्तस्य भासितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहनस्य ढे तत्प्रत्यस्य च नयः शुचिस्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथ यथा पुर्योपर्यायेन हनस्तौ अचिनलौ आतो युक्चिणकृतौ नोदात्तोपदेशस्य मन्तस्यानाच्छमे जनिवध्योश्च अर्तिह्रीव्लीरीक्नुयि क्षमायातां पुग्नौ साक्षासाह्वाव्यावेपां युक् वो विधुननेजुक् लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने भियो हेतुभये सुक् स्फायो वः सदीर्घतौतः स्रुवापोऽन्यतरस्यां प्रत्यस्थात् कात् पूर्वस्यातिदाप्यसुपः न यासयो उदीचामातः स्थाने यक्पूर्वाया भस्त्रैषा जाज्ञा द्वा स्वाने पूर्वाणामपि अभासितपुंसकाच्च आदाचार्याणां ठस्येकः इषुसूक्तान्तात्कः चजोकुघिनन्यतो तिनङ्गक्वादीनां च होहन्तिर्इयनिर्णयेषु अभ्यासाच्च हेरचङ्गी संलिटोर्जे विभासाचे न क्वादे अजिव्रज्योश्च भुजनिब्जो पाण्युपतापयो प्रयाजा अनुयाजौ यज्ञाङ्गे वैचेर्गतौ ओक उचहके न आवश्यके यजियाचिरुच्यप्रवचर्चश्च वचो अशब्दसंज्ञायां प्रयोज्यनियोज्यौ शक्यार्थे भोज्यं वच्ये घोर्लोपो लेटि वा ओतस्यनि अक्षस्याचि लुग्वा दुहदिह लिह गुहामात्मने पदे दन्त्ये समामष्टानां दीर्घस्यणि ष्ठिभु क्लमु चमांसिति क्रमः परस्मै पदेषु इषु गमे यमांच्छ पाघ्राधमास्थाम्नादान दृश्यर्ति सरति सद सदां पिबजिघ्रधम तिष्ठमन यच्च पश्यर्च धौसीय सिदा ज्ञाजनुर्जा क्वादिनां हरस्वः मिनातिर्निगमे मिदेर्गुणः जुषी च सार्वधातुकार्धधातुकयो जाग्रो अवीक्षिणल इङ्गित्सु पुगन्तलघुपदस्य च नाभ्यस्तस्याचिपिति सार्वधातुके भूसुवोऽस्तिङि उषो वृद्धिर्लुकि हलि उर्णोतिर्विभाषा गुणो अपृक्ते तृण इं ब्रुव इट यङो वा तूरुस्तु संयमः तूरुअस्तु संयमः सर्वधातुके अस्ति शिचोऽपृक्ते बहुलं छन्दसि हृदश्च पञ्चभ्यः अडगार्गगालवयो अधः सर्वेषाम् अतो दीर्घो यञि सुपि च बहुवचने झल्येत् ओसि च आङ्गी चापः सम्बुद्धौ च अम्बार्थनद्युर्हरस्वः हरस्वस्य गुणः जसि च ऋतोऽङ्गी सर्वनामस्थानयो घेरिङ्गति आणनद्या याडापः सर्वनाम्नस्याढ्रस्वश्च विभाषा द्वितीया तृतीयाभ्याम् अङ्गेरां नद्यां निभ्यः इदुद्भ्याम् औत् अच्छिघे आङ्गो न अस्त्रियाम् इति पाणिनीयसूत्रपाठे सप्तमोऽध्यायस्य तृतीयः पादः।